नमः श्रुताय च सुतसेनाय च नमो दन्दभ्याय च अनन्याय च नमो दष्णवे च प्रविशाय च नमो निषङ्गणे च श्रीमते च नमः तीक्ष्णे सवे च इदिने च नमः स्व वेदाय च सुधन्वने च नमः सत्याय च बुद्ध्याय च नमः काट्याय च नीप्याय च नमः शोध्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कोप्याय च पट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ध्रियाय च पत्याय च नमो वात्याय च रेक्ष्याय च नमः वासव्याय च वासवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः सिंहाय च सुते नमः उग्राय च भीमाय च नमः अग्रेपदाय च दूरेपदाय च नमः अन्ध्रे च अनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः स्थानाय नमः सम्भवे समयो भवे च नमः शङ्कराय च नमः शिवाय च नमः शिवाय च नमः श्रीयस्याय च पुण्याय च नमः पाद्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः साध्याय च लाध्याय च नमः शिष्टाय च वेद्याय च नमः श्रद्धाय च प्रभास्याय च नमः हिरण्याय च प्रभ्याय च नमः किं सदा चक्षेणाय च नमः कपर्दिने च कुलसय्य च नमः अघोष्याय च वृक्षाय च नमः स्थल्याय च गेशाय च नमः हृदयाय च निवेष्टाय च नमः पाकं सव्याय च रस्याय च नमः स्वस्याय च हर्त्याय च नमः अलोप्याय च अलोप्याय च नमः ओभ्याय च शौर्याय च नमः वर्णाय च वर्णसव्याय च नमः गुरमाणाय च विघ्नते च नमः।